विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्।
ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्।
ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्।
ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्। ओम विश्वमात्रे च विद्महे शिवप्रदायै च धीमहि तन्नो भवानी प्रचोदयात्।